श्रीरामो रामभद्रश्च रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसलेयखरध्वंसी विराधवधपण्डितः। विभीषणपरित्राता हरकोदण्डखण्डनः। सप्तताळप्रभीता च दशग्रीवशिरोहरः। जामदग्न्यमहादर्पदळनस्ताटकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजः। दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः। अहल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः। जयन्तत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवाधिदेवश्च मृतवानरजीवनः। मायामारीच हन्ता च महादेवो महाभुजः। सर्वदेवस्तुतसौम्यो ब्रह्मण्यो मुनिसंस्तुतः। महायोगी महोदार सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः स्मृतसर्वाघननाशनः। आदिपुरुषः परमपुरुषो महापुरुष एव च। पुण्योदयो दयासार पुराणपुरुषोत्तमः। स्मितवक्त्रोमितभाषी पूर्वभाषी च राघवः। अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवाराशिः सर्वतीर्थमयो हरिः। श्यामाङ्गसुन्दरशूरः पीतवासाधनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। विभीषणप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परब्रह्म सच्चिदानन्दविग्रहः। परं ज्योति परं धाम पराकाशः परात्परः। परेशः पारगः पार सर्वदेवात्मकः परः। परेशः पारगः पार सर्वदेवात्मकः परः। श्रीरामाष्टोत्तरशतं भवतापनिवारकं। सम्पत्करं त्रिसन्ध्यासु पठतां भक्तिपूर्वकं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताया पतये नमः। ॐ श्रीरामो रामभद्रश्च। रामभद्रश्च रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसलेयखरध्वंसी विराधवधपण्डितः। विभीषणपरित्राता हरकोदण्डखण्डनः। सप्तताळप्रभीता च दशग्रीवशिरोहरः। जामदग्न्यमहादर्पदळनस्ताटकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजः। दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः। अहल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः। जयन्तत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवाधिदेवश्च मृतवानरजीवनः। मायामारी च हन्ता च महादेवो महाभुजः। सर्वदेवस्तुतसौम्यो ब्रह्मण्यो मुनिसंस्तुतः। महायोगी महोदार सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः स्मृतसर्वाघननाशनः। आदिपुरुषः परमपुरुषो महापुरुष एव च। पुण्योदयो दयासार पुराणपुरुषोत्तमः। स्मितवक्त्रोमितभाषी पूर्वभाषी च राघवः। अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवाराशिः सर्वतीर्थमयो हरिः। श्यामाङ्गसुन्दरशूरः पीतवासाधनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। विभीषणप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परब्रह्म सच्चिदानन्दविग्रहः। परं ज्योति परं धाम पराकाशः परात्परः। परेशः पारगः पार सर्वदेवात्मकः परः। परेशः पारगः पार सर्वदेवात्मकः परः। श्रीरामाष्टोत्तरशतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यासु पठतां भक्तिपूर्वकं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताया पतये नमः। ॐ श्रीरामो रामभद्रश्च। रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसलेयखरध्वंसी विराधवधपण्डितः। विभीषणपरित्राता हरकोदण्डखण्डनः। सप्तताळप्रभीता च दशग्रीवशिरोहरः। जामदग्न्यमहादर्पदळनस्ताटकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजः। दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः। अहल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः। जयन्तत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवाधिदेवश्च मृतवानरजीवनः। मायामारीच हन्ता च महादेवो महाभुजः। सर्वदेवस्तुतसौम्यो ब्रह्मण्यो मुनिसंस्तुतः। महायोगी महोदार सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः स्मृतसर्वाघननाशनः। आदिपुरुषः परमपुरुषो महापुरुष एव च। पुण्योदयोदयासार पुराणपुरुषोत्तमः। स्मितवक्त्रोमितभाषी पूर्वभाषी च राघवः। अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवाराशिः सर्वतीर्थमयो हरिः। श्यामाङ्गसुन्दरशूरः पीतवासाधनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। विभीषणप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परब्रह्म सच्चिदानन्दविग्रहः। परं ज्योति परं धाम पराकाशः परात्परः। परेशः पारगः पार सर्वदेवात्मकः परः। परेशः पारगः पार सर्वदेवात्मकः परः। श्रीरामाष्टोत्तरशतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यासु पठतां भक्तिपूर्वकं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताया पतये नमः। श्रीरामो रामभद्रश्च। रामभद्रश्च रामचन्द्रश्च शाश्वतः। राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः। जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः। विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः। वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः। सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः। कौसलेयखरध्वंसी विराधवधपण्डितः। विभीषणपरित्राता हरकोदण्डखण्डनः। सप्ततालप्रभीता च दशग्रीवशिरोहरः। जामदग्न्यमहादर्पदळनस्ताटकान्तकः। वेदान्तसारो वेदात्मा भवरोगस्य भेषजः। दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः। त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः। त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः। अहल्याशापशमनः पितृभक्तो वरप्रदः। जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः। ऋक्षवानरसङ्घाती चित्रकूटसमाश्रयः। जयन्तत्राणवरदः सुमित्रापुत्रसेवितः। सर्वदेवाधिदेवश्च मृतवानरजीवनः। मायामारी च हन्ता च महादेवो महाभुजः। सर्वदेवस्तुतसौम्यो ब्रह्मण्यो मुनिसंस्तुतः। महायोगी महोदार सुग्रीवेप्सितराज्यदः। सर्वपुण्याधिकफलः स्मृतसर्वाघननाशनः। आदिपुरुषः परमपुरुषो महापुरुष एव च। पुण्योदयो दयासार पुराणपुरुषोत्तमः। स्मितवक्त्रोमितभाषी पूर्वभाषी च राघवः। अनन्तगुणगम्भीरो धीरो दात्तगुणोत्तमः। मायामानुषचारित्रो महादेवादिपूजितः। सेतुकृज्जितवाराशिः सर्वतीर्थमयो हरिः। श्यामाङ्गसुन्दरशूरः पीतवासाधनुर्धरः। सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः। विभीषणप्रतिष्ठाता सर्वावगुणवर्जितः। परमात्मा परब्रह्म सच्चिदानन्दविग्रहः। परं ज्योति परं धाम पराकाशः परात्परः। परेशः पारगः पार सर्वदेवात्मकः परः। परेशः पारगः पार सर्वदेवात्मकः परः। श्रीरामाष्टोत्तरशतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यासु पठतां भक्तिपूर्वकं। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीताया पतये नमः। इति श्रीरामाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।